श्री श्री सच्चिदानंदेन्द्र सरस्वती सद्गुरुपादुकाभ्याम नमः। ओम शांति शांति शांति। अद्य शार्वरिनाम संवत्सरे दक्षिणायने शरद ऋतौ शुद्ध निज आश्वेज मासे शुक्लपक्षे द्वादशी तिथि वासरः बुधवासरः। आंग्ल भाषा कैलेंडर मध्ये तो 2020 अक्टोबर 28 अष्टाविंशतितमः दिनांकः अस्मिन् दिने। अस्मिन् दिने गुरुणाम् अनुग्रहेण तथा भवतां सर्वेषामपि आशीर्भिः एकं विशेष प्रवचनम् आयोजितमस्ति संस्कृतभाषायां। तत्त्वमसि इति विषयमधिकृत्य प्रवचनम् आयोजितमस्ति विशेषतः सद्गुरुप्रसादेन सर्वेपि ज्ञानभक्तिवैराग्यसम्पन्नास्सन्तः अस्मिन्नेव जन्मनि ब्रह्मज्ञानं प्राप्य सर्वेपि जीवन्मुक्ताः भवन्तु इति प्रार्थयामि। उपन्यासस्य विषयः तत्त्वमसि इति वाक्यम्, तत्त्वमसि इति मन्त्रः, तत्त्वमसि इति एतत् पदम् अत्यन्तप्रसिद्धम्। विशेषतः अद्वैतवेदान्तसिद्धान्ते, शाङ्कराद्वैतवेदान्तसिद्धान्ते तत् त्वम् असि इति त्रीणि पदानि त्रिभिः सिद्धम् एकं वाक्यं तत्त्वमसि इति, तत्त्वमसि इति एतद्वाक्यम् अत्यन्तप्रसिद्धं सारतमं तात्पर्यभूतञ्च वर्तते। अतः अस्य तत्त्वमसि वाक्यस्य अभिप्रायः कः, कस्मिन् सन्दर्भे इदं वाक्यम् आगतं, भगवत्पादाः शङ्कराचार्याः तथा तच्छिष्याः सुरेश्वराचार्याः तत्त्वमसि वाक्यार्थविषये किं वा वदन्ति इति एतत् सर्वमपि संक्षेपतः एकघण्टासमये वक्तुमिच्छामि। प्रप्रथमतः तत्त्वमसि इत्येतद् वाक्यम्, अस्मिन् वाक्ये त्रीणि पदानि विद्यन्ते, त्रयः शब्दाः विद्यन्ते, तत् त्वम् असि, असीति दैर्घ्यं मास्तु, असि तत् प्लस् त्वं प्लस् अति इति त्रीणि पदानि विद्यन्ते। त्रिभिः पदैः सिद्धम् इदं वाक्यं तत् त्वम् असि इति। अत्र तत् शब्दः प्रथमः, त्वं शब्दः द्वितीयः, असि शब्दः तृतीयः। तत्पदं प्रथमं, त्वं पदं द्वितीयम्, असि पदं तृतीयमिति सम्यक् ज्ञातव्यम्। अनन्तरम् इदं वाक्यम् औपनिषदं वाक्यं, न रामायणीयं वाक्यं, न च महाभारतीयं वाक्यम्, अथवा न च स्मृतीनामिदं वाक्यं। तत्त्वमसि इत्येतद् वाक्यं मन्त्रः, मन्त्रः नाम वेदेषु आगतः मन्त्रः। अयं मन्त्रः छान्दोग्योपनिषदि षष्ठे अध्याये आगच्छति, नववारम् अयं मन्त्रः छान्दोग्योपनिषदि उपदिष्टः अस्ति। अस्य मन्त्रस्य पूर्वोत्तरभागं वदामि। अस्य मन्त्रस्य पूर्वभागः अस्ति, उत्तरभागश्चस्ति, मध्ये आगतः तत्त्वमसि इत्ययं मन्त्रः। सम्पूर्णमन्त्रं वदामि, कृपया सर्वैः श्रूयताम्। स य एषोऽणिमा ऐतदात्म्यमिदं सर्वं तत्सत्यं
स आत्मा तत्त्वमसि श्वेतकेतो इति होवाच। अयम् मन्त्रः छान्दोग्योपनिषदि वर्तते। बुद्धालकः स्वपुत्रं श्वेतकेतुम् उद्दिश्य उक्तवान् अस्ति। श्वेतकेतुः अत्र पुत्रः, उद्दालकः अत्र जनकः अथवा पिता। पित्रा उद्दालकेन पुत्राय श्वेतकेतमे उपदिष्टः अयं मन्त्रः। एतत् प्रप्रथमतः ज्ञातव्यम्। कोऽर्थः? स य एषो अणिमा, सः एषः आत्मा अणिमा अत्यन्तं सूक्ष्मः। हे श्वेतकेतो, हे पुत्र, हे शिष्य, अयं प्रत्यगात्मा अत्यन्तं सूक्ष्मः। स य एषः अणिमा, अणिमा नाम सूक्ष्मतमः, अणिमा नाम निरुपाधिकः, अणिमा नाम मनः इन्द्रिय अगोचरः इत्यर्थः। एतं प्रत्यगात्मानं चक्षुर्भ्यां द्रष्टुं न शक्यते, कुतः? सूक्ष्मतमत्वात्। इमम् आत्मानं मनसा अपि द्रष्टुं न शक्यते, कुतः? सूक्ष्मत्वात्। अयमात्मा आकाशवत् व्यापकः, आकाशवत् सूक्ष्मः, आकाशवत् निरवयवश्च वर्तते इति वक्तुं सः एषः आत्मा अणुः विद्यते। स य एषो अणिमा ऐतदात्ममिदगं सर्वम्, इदगं सर्वं जगत् यद्दृश्यते, यत् श्रूयते, यद्गृह्यते, एतत् सर्वं जगत्, इदं सर्वं विश्वम्, ऐतदात्म्यम्, एषः आत्मा, यस्य तत् एतदात्म, एतदात्मनः भावः ऐतदात्म्यम्, अयम् आत्मा एव अस्य सर्वस्यापि चराचरात्मकस्य जगतः आत्मभूतः, सारभूतः, प्रत्यगात्मभूतः, कारणभूतः आत्मा, ऐतदात्ममिदगं सर्वं। प्रसिद्धं वाक्यम् इदं सर्वं जगत्, अयं सर्वः प्रपञ्चः, ऐतदात्म्यः, अयमेव आत्मा, अस्य प्रपञ्चस्य तात्पर्यभूतः, सारभूतः, कारणभूतः, हृदयस्थः इत्यर्थः। ऐतदात्ममिदगं सर्वं, तत् सत्यं, तत् ब्रह्म, निरुपाधिकं ब्रह्म, निरवयवं ब्रह्म, निष्प्रपञ्चं ब्रह्म, तथा निर्गुणञ्च ब्रह्म, निर्विशेषं ब्रह्म, एकमेव सत्यं, तत् सत्यम् अस्मिन् विशाले प्रपञ्चे एकमेव परं ब्रह्म, तत् परमेव ब्रह्म सत्यम्, इतरत् सर्वं मिथ्याभूतम् इति उद्दालकः पिता स्वपुत्राय श्वेतकेतवे उपदिशति। ऐतदात्ममिदगं सर्वं, तत् सत्यं, सः आत्मा, सः प्रत्यगात्मा, सर्वेषां प्रत्यगात्मा, तदेव ब्रह्म, सर्वेषां प्राणिनां प्रत्यगात्मभूतम्। ये ये प्राणिनः नामरूपधारिणः विद्यन्ते, व्याघ्रः, सिंहः, सर्पः, मर्कटः, कपिः इति यान् वयं वदामः, एते मनुष्याः, एते राक्षसाः, एते देवाः इति यान् यान् वयं वदामः, एतत् पुस्तकम्, एषः कटः, एषः हस्तः, एतत् चक्षुः इति नामरूपाभ्यां सहितत्वेन ये ये पदार्थाः प्रपञ्चे सन्ति, सर्वेऽपि एते पदार्थाः आत्मवन्तः। एतेषां सर्वेषां पदार्थानां, सर्वेषां प्राणिनां, सर्वेषां मनुष्याणां सः आत्मा, तदेव ब्रह्म आत्मा, आत्मा हि नाम स्वरूपम्, ब्रह्मस्वरूपमेव जगत्, सर्वमिदं जगत् ब्रह्मस्वरूपम्,
अब्रह्मतत्त्वं नाम किञ्चिदपि नास्ति। यज्ज दृश्यते, यज्ज श्रूयते, यज्ज स्मर्यते, यज्ज मनसा चिन्त्यते, यज्ज किञ्चित् जगत् सर्वं दृश्यते श्रूयते पिव अन्तः बहिश्च तत्सर्वं ब्रह्मैव अवस्थितं सः आत्मा। अनन्तरं वदति पिता, तत्त्वमसि श्वेतकेतो। हे श्वेतकेतो, हे मम पुत्र, हे सौम्य, हे शिष्य, तत् त्वमसि, तदेव ब्रह्म त्वमसि। त्वं श्वेतकेतुः इति यः पदार्थः दृश्यते सः श्वेतकेतुर्नाम पदार्थः परमार्थतः तदेव ब्रह्म। ब्रह्मैव त्वमसि, ब्रह्मैव सर्वे प्राणिनः, ब्रह्मैव सर्वे मनुष्याः, ब्रह्मैव सर्वाणि वस्तूनि, सर्वे पदार्थाः ब्रह्मस्वरूपा एव भवन्ति इति वदति। तत्त्वमसि श्वेतकेतो इति अयं मन्त्रः पूर्णः। पुनः वदामि, सम्यक् श्रूयताम्, अयं परिपूर्णः मन्त्रः। स य एषो अणिमा ऐतदात्म्यमिदं सर्वं तत्सत्यं स आत्मा तत्त्वमसि श्वेतकेतो। मम सद्गुरवः परमपूज्याः सच्चिदानन्देन्द्र सरस्वती स्वामिनः यदा मम एतं भागं पाठितवन्तः तदा एकं वाक्यम् उक्तवन्तः। हे राजो, हे सौम्य, मां प्रति श्रीचरणाः उक्तवन्तः, हे सौम्य, हे राजो, श्रूयताम्, यदि एकेचित् आगत्य अद्वैतवेदान्तसिद्धान्तस्य सारम् एकेन वाक्येन उच्यतामिति पृच्छन्ति, शाङ्करद्वैतवेदान्तसारम् उपनिषत्सारम् एकेन मन्त्रेण वद इति यदि ये केचित् पृच्छन्ति तदा अयं मन्त्रः वक्तव्यः। सर्वेषां वेदान्तानां, सर्वासाम् उपनिषदां, सर्वेषां शास्त्राणां तात्पर्यं किं, सारः कः इति पृष्टे, स य एषो अणिमा ऐतदात्म्यमिदं सर्वं तत्सत्यं स आत्मा तत्त्वमसि श्वेतकेतो इति अस्मिन् मन्त्रे सर्ववेदान्तानां सारः, सर्व उपनिषदां सारः, सर्ववेदानां सारः, सर्वशास्त्राणां सारः अन्तर्हितः अस्ति इति वक्तव्यम् इति मम पूज्यपादाः सद्गुरुवरेण्याः मां प्रति तदा तदा वदन्तः आसन्। भवतु नाम इदानीं प्रगतः विषयः कः, तत्त्वमसि वाक्यार्थः। अत्र वाक्ये तत्त्वमसि इति एकं वाक्यं विद्यते। अस्मिन् वाक्ये त्रीणि पदानि सन्ति, तत्पदं, त्वं पदम्, असि पदं च। असि पदं तु क्रियापदम्। असि इत्युक्ते कोऽर्थः, इदानीं त्वम् असि, भवसि इत्यर्थः। असभुवि इत्येतस्मात् धातोः उत्पन्नम् इदं क्रियापदम्। अस्ति, स्तः, सन्ति। असि, स्थः, स्थ। अस्मि, स्वः, स्मः इति। अस्ति इत्युक्ते रामः कुत्र अस्ति, रामः अरण्ये अस्ति। त्वं कुत्रासि, त्वम् इदानीं देवस्थाने असि। अहं कुत्र अस्मि, इदानीम् अहं गृहे अस्मि। तथा अत्र असि इति वर्तमानकाले अथवा लटि, एतत् मध्यमपुरुषे प्रथमपुरुष एकवचने रूपम् असि इति क्रियापदम्। किम् असि त्वं, किं त्वं श्वेतकेतुः असि, न। किं त्वं मनुष्यः असि, न। किं त्वं
मम पुत्र असी न किं त्वं जीव असी न किं त्वं संसारी असी न किंतु तत् त्वमसी तदेव ब्रह्मत्वमसी। हे श्वेतकेतो, हे जिज्ञासो, हे मुमुक्षो, हे अध्यात्म साधकम्, त्वं परमार्थतः न मर्त्यः न जीवः न कर्ता न भोक्ता, त्वं अजम् अजरम् अमरम् अमृतम् अभयम् यद् ब्रह्म विद्यते तदेव ब्रह्म त्वम् असि सर्वदा भवतः स्वरूपं ब्रह्मैव इति अस्य मन्त्रस्य अर्थः। अयं मन्त्रः महावाक्यत्वेन प्रसिद्धः। एवं चत्वारः वेदाः ऋग्वेदः यजुर्वेदः सामवेदः अथर्ववेदः इति चत्वारः वेदाः सन्ति। चतुर्णां वेदानां सारोपदेशतमत्वेन सारतमत्वेन उपदेशतमत्वेन प्रसिद्धानि चत्वारि महावाक्यानि। महावाक्यं नाम किम्? जीवेश्वरयोः विद्यमानाम् अविद्यां निरस्य भेदं परिहृत्य यानि वाक्यानि जीवेश्वरयोः एकत्वं प्रतिपादयन्ति। जीवानाम् ईश्वरेण ऐकात्म्यं यानि वाक्यानि प्रतिपादयन्ति तेषां वाक्यानां नामधेयं महावाक्यानि इति। एतानि महावाक्यानि अनेकानि सन्ति उपनिषत्सु, तथापि प्राधान्येन चत्वारि महावाक्यानि इति प्रसिद्धानि सन्ति। सर्वैः पण्डितैः अभ्युपगतानि स्वीकृतानि वाक्यानि चत्वारि एव। कानि तानि? ऋग्वेदः प्रथमः। ऋग्वेदे आगता उपनिषत् ऐतरेयोपनिषत्, ऐतरेयोपनिषत् ऋग्वेदीया। तस्याम् ऐतरेयोपनिषदि प्रसिद्धं महावाक्यं किं? प्रज्ञानं ब्रह्म, प्रज्ञानं चैतन्यरूपः अयं जीवः यः विद्यते अयं जीवः ब्रह्मैव न तु जीवः न च मर्त्यः इति ऐतरेयोपनिषदि महावाक्यं विद्यते। प्रज्ञानं ब्रह्म इति एतत् महावाक्यं ऋग्वेदीयं महावाक्यम्। अनन्तरं यजुर्वेदीयं महावाक्यं शुक्रयजुर्वेदीय शतपथब्राह्मणे आगता उपनिषत् बृहदारण्यकोपनिषत्, बृहदारण्यकोपनिषदि प्रसिद्धं महावाक्यं किम्? अहं ब्रह्मास्मि, अहं जीवः, अहं प्रत्यगात्मा, परमार्थता ब्रह्मैवाहमस्मि। नाहं जीवः, नाहं सुब्राजशर्मा, नाहं सञ्जीवमूर्तिः, नाहं वेङ्कटेशगणेशभट्टः, अहं ब्रह्मास्मि इति एतत् महावाक्यं यजुर्वेदस्य। तथा सामवेदीयं महावाक्यं तत्त्वमसि इति सामवेदीया उपनिषत् छान्दोग्योपनिषत्, छान्दोग्योपनिषत् तथा केनोपनिषतो इति द्वे उपनिषदौ सामवेदीये। एतयोः उपनिषदोः भगवान् शङ्करः स्वीयं भाष्यं रचितवान् अस्ति। अत्र छान्दोग्ये विद्यमानं महावाक्यं किं? तत्त्वमसि तदेव त्वमसि न तु जीवोऽसि इति तृतीयं महावाक्यम्। चतुर्थं तु महावाक्यम् अथर्ववेदीयम्। अथर्ववेदस्य उपनिषदः तिस्रः, उपनिषच्छब्दः स्त्रीलिङ्गः, तिस्रः उपनिषदः। अथर्ववेदस्य वेदान्ताः त्रयः, मुण्डकोपनिषत्, प्रश्नोपनिषत्, माण्डूक्योपनिषतो इति एताः तिस्रः उपनिषदः अथर्ववेदीयाः। अथर्ववेदे प्रसिद्धं महावाक्यं किम्? अयमात्मा ब्रह्म
सोयमात्मा चतुष्पात् अयमात्मा जीवत्वेन संसारित्वेन मर्त्यत्वेन अविद्यया दृश्यमानः अयमात्मा परमार्थतः ब्रह्मैव इति एवं चत्वारि महावाक्यानि सन्ति चतुर्षु वेदेषु सारतमत्वेन प्रसिद्धानि एतानि चत्वारि महावाक्यानि एतेषां चतुर्णां महावाक्यानां मध्ये प्रज्ञानं ब्रह्म अहं ब्रह्मास्मि तत्त्वमसि अयमात्मा ब्रह्म इति चतुर्णां महावाक्यानां जीवेश्वर ऐक्यप्रतिपादकानां मध्ये तत्त्वमसि इत्येतत् महावाक्यं सुप्रसिद्धं तत्त्वमसि महावाक्यं सर्वव्यापकं भगवत्पादाः शंकराचार्याः तत्त्वमसि महावाक्यं स्वीयभाष्येषु शतशः उद्धृतवन्तः शतवारं मान्यमित्रवर्याः सञ्जीवमूर्तयः वदन्ति ब्रह्मसूत्रशाङ्करभाष्ये एकस्मिन्नेव शतद्वयं वा शतत्रयं वा वारं मोर् देन् 200 टैम्स् ब्रह्मसूत्रशाङ्करभाष्ये तत्त्वमसि वाक्यं भगवता शङ्कराचार्येण उद्धृतमिति वदन्ति मम आश्चर्यं भवति तत्त्वमस्य महावाक्यं शङ्करभगवत्पूज्यपादाचार्याणां हृदयं तत्त्वमस्य महावाक्यं सर्वासाम् उपनिषदां सारभूतं वाक्यं सर्वेषां वेदान्तानां परमतात्पर्यं किं तत्त्वमसीति तत्त्वमसि विषयमधिकृत्य शत उपन्यासान् कर्तुं शक्यन्ते तावान् विषयः विद्यते एकसंवत्सरपर्यन्तं प्रतिदिनं तत्त्वमसि वाक्यमधिकृत्य चिन्तनं कर्तुम् अथवा तत्त्वविचारं कर्तुम् अत्र विषयः विद्यते तत्त्वमसि महावाक्यम् अत्यन्तप्रसिद्धं तत्त्वमसि महावाक्ये अद्वैतवेदान्तस्य सर्वेऽपि विषयाः प्रतिपादितास्सन्ति अनन्तरं तत्त्वमसि वाक्यं कस्य उपदिश्यते साधकस्य यः साधकः यः तत्त्वजिज्ञासुः यः मुमुक्षुर्वर्तते मुमुक्षवे सद्गुरुः ब्रह्मनिष्ठः ब्रह्मविद्याचार्यः वदति हे शिष्य त्वं न शिष्यः हे साधक न त्वं साधकः हे मुमुक्षो न त्वं परमार्थतः मुमुक्षुः किन्तु तत्त्वमसि ब्रह्मैव त्वमसि इति वदति गुरुः वदति शिष्यः शृणोति अर्थबोधः यदि भवेत् तदा शिष्यः कथं भवेत् सिद्धः योग्यः अधिकारी भवेत् इदानीं कश्चन प्रसिद्धः विज्ञानी विद्यते सः प्रसिद्धः विज्ञानी क्वाण्टम् थियरीम् अधिकृत्य यत्किञ्चित् सम्यक् वदति सर्वेषां ज्ञायते वा नैव शतजनानां मध्ये एकस्य वा द्वयोर्वा त्रयाणां वा अर्थबोधो भवति कुतः ते एम् एस् सि कृतवन्तः इति मादृशानां वेदान्तिनां न किञ्चित् ज्ञायते कुतः ग्रहण अधिकार अभावात् अतः तत्त्वमसीति वाक्यार्थग्रहण अधिकारसिद्ध्यर्थं किं कर्तव्यं साधनचतुष्टय सम्पत्तिः प्राप्तव्या प्रप्रथमतः अथातो ब्रह्म जिज्ञासा इति वदन्ति भगवन्तः बादरायणाचार्याः अथ नित्यानित्यवस्तुविवेकः अनन्तरम् इहामुत्रार्थफलभोगविरागः तृतीयं शमः दमः उपरतिः तितिक्षा श्रद्धा समाधानमिति शमादिषट्कसम्पते अनन्तरं तु मुमुक्षुत्वम् इति एतानि चत्वारि साधनानि येषां विद्यन्ते ते एव अध्यात्मसाधकाः अत्र साधनसम्पद्वत्वं
बहु मुख्यम अंतःकरणे वैराग्याभावे सति विवेकाभावे सति शमदमाद्य साधन अभावे सति मुमुक्षुत्व अभावे सति नैवार्थबोधो भवति तत्त्वमसीति किं भवति केवलं शुकपाठ गिरिपाठो भवति न शुकपाठोऽयम् अनुभवपाठ यथा लोके यः कोऽपि मनुष्यः भवतु दरिद्रो वा भवतु बुद्धिमान् वा भवतु मूर्खो वा भवतु पण्डितो वा भवतु श्रीमान् वा भवतु अथवा कृषिकः भवतु महाराजः भवतु चक्रवर्तिर्वा भवतु सर्वेषाम् उपरि पुनः दशरूप्यक नोट् निक्षिप्ते किमेतत् दशरूप्यकाणि कथं वदति एतत् शतरूप्यकं नोट् एतत् पञ्चशतरूप्यकं नोट् इति वदति सः बुद्धिमान् वा भवतु दड्डो वा भवतु कथं वदति आसक्तिर्वर्तते धनविषये सर्वेषां ज्ञानं विद्यते अहं तुभ्यं दशसहस्राणि यच्छामि इत्युक्ते दशसहस्राणि यच्छा इति हस्तौ निक्षिपते कुतः दशसहस्राणि जानाति तथैव तत्त्वमसि इत्युक्ते तत् किम् असि किं न जानाति कुतः अन्तःकरणशुद्धिर्नास्ति प्रप्रथमतः जिज्ञासुना मुमुक्षुणा भाव्यम् सः मुमुक्षुर्भवेत् अहम् अस्मात् संसारसागरात् आत्मानं मोचयितुमिच्छामि मम जन्मान्तरं मास्तु देहान्तरं मास्तु धनं मास्तु ऐश्वर्यं मास्तु स्वर्गलोकस्य नास्तु मया अत्यन्तम् इष्टं वस्तु मोक्ष एव इति यस्य मनसि विद्यते तत्त्वजिज्ञासवे तादृशाय मुमुक्षवे अयं मन्त्रः उपदेष्टव्यः अत्र तादृशः जिज्ञासुः श्वेतकेतुः श्वेतकेतुः इत्युक्ते श्वेताकेतुः शुद्धान्तःकरणः इत्यर्थः यथा अर्जुनः इत्युक्ते शुद्धमनः इत्यर्थः तथैव अत्रापि श्वेतकेतुर्नाम श्वेतः शुद्धः रागद्वेषादिदोषविवर्जितः केतुः अन्तःकरणं यस्य सः श्वेतकेतुः शुद्धान्तःकरणः इत्यर्थः येषाम् अन्तःकरणं शुद्धं विद्यते येषाम् अन्तःकरणे कामः क्रोधः लोभः मदः मात्सर्यः इति दोषाः न विद्यन्ते यस्य अन्तःकरणं शुद्धमस्ति तस्मै तत्त्वजिज्ञासवे सद्गुरुणा उपदिश्यते अयं मन्त्रः अतः प्रप्रथमतः ज्ञातव्यम् अस्य मन्त्रस्य अर्थम् अवगन्तुं मया मुमुक्षुणा भाव्यमिति अनन्तरम् अयं मन्त्रः किमर्थं प्रयुज्यते गुरुणा गुरुः एकः शिष्यः एकः एतयोर्मध्ये प्रविष्टोऽयं मन्त्रः गुरुणा शिष्याय अयं मन्त्रः उपदिश्यते तत्त्वमसि इति सामान्यतः मन्त्रः इत्युक्ते अस्माकं मनसि कीदृशी भावना आगच्छति ओ मन्त्रः गायत्री मन्त्रः तथा हरे राम इति हरे राम मन्त्रः सूर्यमन्त्रः तथा गौरीमन्त्रः इति मन्त्रः इत्युक्ते जप्यः मन्त्रः इति वयं वदामः मन्यामहे श्रीराम जय राम जय जय राम राममन्त्रः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् गायत्री मन्त्रः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते गौरी मन्त्रः ॐ नमः शिवाय शिवमन्त्रः ते सर्वे मन्त्राः जपार्थं विनियुज्यन्ते ते मन्त्राः जप्याः प्रतिदिनं दशवारम् अथवा शतवारम्
अथवा सहस्रवारम अयम मंत्र जप्यः इति गुरुः वदति अपि तु अत्र तत्त्वमसी इत्ययं मंत्रः न जप्यः न जपितुं योग्यः जपाय जपानुष्ठानार्थम् अयं मंत्रः न प्रयोक्तव्यः ओम तत्त्वमसि ओम तत्त्वमसि ओम तत्त्वमसि इत्युक्ते स अज्ञः भवति मूर्खो भवति यु आर् ब्रह्मन् इत्युक्ते चिन्तते किं हस्तं प्रति तत्त्वमसि इति वक्तव्यम् अथवा किं पुस्तकं प्रति तत्त्वमसि इति वक्तव्यं जपे कृते सति कं प्रति उपदिश्यते अतः तत्त्वमसि इति इदं वाक्यं मन्त्रः इति नैव वक्तव्यं तत्त्वमसि मन्त्रः अहं ब्रह्मास्मि इति मन्त्रः प्रज्ञानं ब्रह्म इति मन्त्रः अयमात्मा ब्रह्म इति मन्त्रः इत्युक्ते अस्माकं मनसि भ्रमः जायते भ्रान्तिर्जायते ओहो मन्त्रः मन्त्रो नाम जपार्थम् उपयुज्यमानं वाक्यम् इति मन्यामहे अतः यद्यपि तत्त्वमसि इत्येतद् वाक्यं मन्त्ररूपेण विद्यते तथापि मन्त्रः इति नैव वक्तव्यं किन्तु तत्त्वमसि वाक्यमित्येव वक्तव्यम् अस्मिन् वाक्ये केवलं तत्त्वम् उपदिश्यते न तु अन्यत् अत्र द्वौ विद्येते एकः गुरुः सः ब्रह्मनिष्ठः सः तत्त्वनिष्ठः सः आत्मनिष्ठः वर्तते गृहस्थो वा भवतु ब्रह्मचारी वा भवतु सन्यासी वा भवतु ब्राह्मणो वा भवतु यस्य अन्तःकरणे अहं ब्रह्मास्मि इति सम्यक् ज्ञाननिष्ठा प्राप्ता स एव ब्रह्मनिष्ठः यथा वदन्ति गौडपादाचार्याः तत्त्वमाध्यात्मिकं दृष्ट्वा तत्त्वं दृष्ट्वा तु वाच्यतः तद्वीभूतस्तदा रामः तत्त्वाति अप्रच्युतो भवेदिति सः तत्त्वनिष्ठः गुरुः एकः अनन्तरम् अन्यः शिष्यः शिष्यः कथं वर्तते परीक्ष्य लोकान् कर्मचितान् ब्राह्मणः निर्वेदमायात् नास्ति कृतः कृतेन तद्विज्ञानार्थं स गुरुमेवाभिगच्छेत् समित्वाणिः श्रोत्रियं ब्रह्मनिष्ठम् इति शिष्यः शिष्यः मुमुक्षुः शिष्यः उत्तमाधिकारी गुरुः ब्रह्मनिष्ठः एतस्य गुरोः सामीप्यम् आगतवान् अस्ति शिष्यः हे सद्गुरो माम् उद्धारय मह्यं तत्त्वज्ञानम् उपदिशा इति प्रार्थयति सन्तुष्टः सन् गुरुः तस्मै स विद्वानुपसन्नाय सम्यक् प्रशान्तचित्ताय शमान्विताय येनाक्षरं पुरुषं वेद सत्यं प्रोवाचतां तत्त्वतो ब्रह्मविद्यां योग्याय शिष्याय तत्त्वजिज्ञासवे मुमुक्षुसाधकाय अवश्यमेव सद्गुरुणा ब्रह्मनिष्ठेन आचार्येण उपदेशः कर्तव्यः उपदेशः कः त्वं पूजां कुरु त्वं जपं कुरु त्वं ध्यानं कुरु त्वं भजनं कुरु इति न किन्तु तत्त्वमसि त्वं ब्रह्मैवासि विचारं कुरु इति वदति अतः अत्र तत्त्वमसि वाक्यार्थविचारणे द्वौ विद्येते एकः आचार्यः अपरः शिष्यः द्वयोर्मध्ये अयम् उपदेशः भवति अनन्तरं तत्त्वमसि इत्यत्र कोऽर्थः इदं वाक्यं वस्तुतन्त्रज्ञानपरं भगवत्पादाः शङ्कराचार्याः वदन्ति वस्तुतन्त्रं ज्ञानं कर्तृतन्त्रं ज्ञानमिति ज्ञानं द्विविधं विद्यते एकस्मिन् ज्ञाने केवलं ज्ञानमात्रम् इदं पुस्तकं ज्ञातम् अयं सूर्यः ज्ञातः अयम् अग्निः अग्निर्दहति सूर्यः प्रकाशते इत्युक्ते चिन्तते
जप्यम किंत तथा उपासन कर्तव्यम नहीं वस्तुतंत्रम ज्ञानम वस्तुधीनम ज्ञानम तथैव गुरुः वदति तत्त्वमसीति तत् ब्रह्म कीदयम् ब्रह्म न जायते म्रियते वा कदाचित् नायं भूत्वा अभविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे अजः अजरः अमरः अमृतः अभयः आत्मा पुल्लिङ्गः अजम् अजरम् अमरम् अमृतम् अभयं ब्रह्म एतद् ब्रह्मैव त्वम् असि अत्र अस्मद्गुरवः परमपूज्याः सच्चिदानन्देन्द्र सरस्वती स्वामिनः पाठसमये वदन्तः आसन् अत्र तच्छब्देन उपनिषत्सु यानि यानि वाक्यानि ब्रह्मपराणि विद्यन्ते तानि सर्वाण्यपि स्वीकार्याणि पुनः वदामि श्रूयतां तत् त्वम् असि इति त्रीणि पदानि प्रथमं पदं तत्पदं तत्पदेन तत् नाम कोऽर्थ तत् नाम सुप्रसिद्धं तत् नाम जगत्कारणभूतं तत् नाम औपनिषदं तत्त्वं तत् नाम सर्वेषां ब्रह्मज्ञानिनाम् अनुभवारूढं तत् दिव्योऽशमूर्तः पुरुषः सभाष्याभ्यन्तरोक्षजः अप्राणः अमनाशुभ्रः शक्षरात् परतः परः इति मुण्डकोपनिषदि यः प्रत्यगात्मा प्रतिपादितः स एव प्रत्यगात्मा अत्र तच्छब्देन उपदिश्यते तथा काठकोपनिषदि अशब्दमस्पर्शमरूपमव्ययम् तथा रसं नित्यमगन्धवच्चयति अनाद्यनन्तं महतः परं ध्रुवं निचायतं मृत्युमुखा प्रमुच्यते अत्र सर्वाणि पदानि नपुंसकलिङ्गे एव वर्तन्ते शब्दं ब्रह्म अस्पर्शं ब्रह्म अरूपमिति शब्दस्पर्शरूपरसगन्धादिवर्जितं नामरूपादिदोषवर्जितं सर्वधर्मवर्जितम् अवयववर्जितम् उपाधिवर्जितं यद् ब्रह्म विद्यते तदेव ब्रह्मत्वमसि न तु त्वं जीवधारी मर्त्यः इत्यर्थः अत्र तदेव ब्रह्म त्वमसि इत्यत्र तच्छब्देन परोक्षत्वेन उपदिष्टमिव दृश्यते तद् ब्रह्म सः महाराजः सः दशरथः सः श्रीरामः इत्युक्ते तच्छब्देन सामान्यतः बहुशः तदिति परोक्षे इति वदामः अत्र तच्छब्देन परोक्षत्वेन निर्दिष्टं ब्रह्म त्वमसि इति प्रत्यक्स्वरूपत्वेन उपदिश्यते यद्ब्रह्म सामान्यतः सर्वे साधकाः किं मन्यन्ते सः परमात्मा नित्यशुद्धबुद्धमुक्तस्वरूपः सः परमात्मा अनोरणीयस्वरूपः सः परमात्मा जगत्कारणभूतः सः परमात्मा सच्चिदानन्दस्वरूपः इत्युक्ते सः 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 इत्युक्ते अनात्मत्वेन गृह्यते अत्र वदति पिता अत्र वदति सद्गुरुः तत् ब्रह्म त्वमसि प्रत्यगात्मस्वरूपमेव ब्रह्मणि विद्यमानं पारोक्ष्यं परोक्षस्वभावं परिहर्तुं त्वमिति शब्दं प्रयुङ्क्ते पिता अस्मद्गुरूणां व्याख्यानं शब्दद्वयं विद्यते तत् अहं तत् त्वं तच्छब्देन ब्रह्म परोक्ष्यमिति वयं वदामः तद्ब्रह्म तथा वर्तते अहं तु संसारी इति वयं मन्यामहे तथा न तच्छब्देन परस्मिन् ब्रह्मणि ये धर्माः अध्यारोप्यन्ते ते सर्वेपि धर्माः त्वय्येव विद्यन्ते निर्बाधिकत्वं निरंशत्वं निरवयवत्वं गुणधर्मराहित्यं एते सर्वेपि धर्माः त्वय्येव विद्यन्ते इति वक्तुं तत्
त्वमसि इत्युच्यते तथैव त्वमित्युक्ते जीवः त्वं गुरुः यदा शिष्यं प्रति वदति इति अहं सुब्राय शर्मा गुरवः वदन्ति सुब्राय शर्मन् त्वं ब्रह्मासि सुब्राय शर्मन् इत्युक्ते संसारित्वं सुब्राय शर्मन् इत्युक्ते कर्तृत्व भोक्तृत्वं सर्वे दोषाः आगच्छन्ति त्वम् इत्युक्ते अहमित्युक्ते ये ये दोषाः आविर्भवन्ति तेषां सर्वेषां दोषाणाम् अपनयनार्थं न त्वं जीवः न त्वं संसारी न त्वं कर्ता भोक्ता न त्वं मृत्यः किन्तु त्वं ब्रह्मैवासि इति तत् त्वं शब्दयोः द्वयोः सामानाधिकरण्येनोपदेशः अस्मद् गुरुवर्याणाम् उपदेशक्रमोऽयं वा सामानाधिकरण्येनोपदेशः सामानाधिकरण्येन समानम् अधिकरणं पदार्थौ द्वौ यथा दाशरथिः श्रीरामः परमसाधुः दाशरथिः दशरथस्य पुत्रं दाशरथिः कः श्रीरामः श्रीरामः एव दाशरथिः दाशरथिः एव श्रीरामः केवलं शब्दद्वयं दाशरथिः इति एकः शब्दः श्रीरामः इति अपरः शब्दः द्वाभ्यां शब्दाभ्यां किं द्वौ पुरुषौ उच्येते नैव एक एव पुरुषः य एव दाशरथिः स एव श्रीरामः य एव श्रीरामः स एव दाशरथिः इति यथा तथैव तत् त्वमिति शब्दद्वयं पदद्वयं यदेव तत् तदेव त्वं यदेव त्वं तदेव तत् इति त्वं तत्पदयोः तत् त्वं पदयोः सामानाधिकरण्येन उपदेशात् किं प्रयोजनं भवति ब्रह्म इत्युक्ते ब्रह्मणि विद्यमानं परोक्षत्वम् ओ ब्रह्म दूरे विद्यते ब्रह्म नाम यत्र कुत्रापि वैकुण्ठे वा कैलासे वा ब्रह्मलोके वा विद्यते इति मिथ्याज्ञानं विद्यते तादृशं मिथ्याज्ञानम् अपह्नोतुं परिहर्तुं गुरुः वदति त्वं तद्ब्रह्म भवतः न भिन्नं विद्यते तदनन्यत्वं त्वत्तः अनन्यभूतं ब्रह्म इति ब्रह्मणि विद्यमानं परोक्षत्वम् अपह्नोतुं त्वमिति शब्दप्रयोगः अहं ब्रह्मास्मि इत्युक्ते अहं नाम जीवः अहं नाम सञ्जीवमूर्तिः अहं नाम बि एन् नटराजः अहं नाम हरिः हरीयः इति वयम् अहमित्युक्ते जीवत्वं स्वीकृत्यैव मन्यामे अहं सुब्राज शर्मा अहं मङ्गलगौरी अहं नागप्रभा इति वयं मन्यामे जीवत्वं विहाय जीवत्वं परिहृत्य त्वं न जीवः त्वं न मर्त्यः त्वं न संसारी किन्तु ब्रह्मैव इति जीवे विद्यमानं संसारित्वं सुखित्वं दुःखित्वञ्च परिहर्तुं तस्मिन् जीवे ब्रह्मशब्दप्रयोगः यदेव ब्रह्म तदेव त्वमसि इत्यत्र ओहो मत्तः ब्रह्म अन्यतु नास्ति अहमेव ब्रह्मास्मि ब्रह्म मत्तः दूरे न कुत्रापि विद्यते इति ज्ञायते अहं ब्रह्मास्मि इत्यत्र अहमेव ब्रह्म अहं ब्रह्मैव इत्युक्ते अहमिति अहं यान् संसारधर्मान् मयि आरोपितवान् अस्मि ते सर्वेऽपि धर्माः अनात्मभूताः देहस्य धर्माः केचित् इन्द्रियाणां धर्माः केचित् मनसः धर्माः केचित् बुद्धेः धर्माः केचित्
प्राणस्य धर्माः केचित् पुत्र पुत्र्याः धर्माः केचित् पत्न्याः धर्माः केचित् तथा पत्युः धर्माः केचित् गृहस्य धर्माः अथवा चतुश्चक्री वाहनस्य धर्माः अनात्मधर्मान् आत्मनि अध्यारोप्य अहं पुत्रवान् अहं बुद्धिमान् अहं श्रीमान् अहं दरिद्रः अहं जामाता अहं पिता अहं स्दुषा अहं माता इति मन्यते एते सर्वेपि अनात्मधर्माः इति द्योतयितुं तर्हि कोऽहं ब्रह्मयमासि तत्त्वमसीति श्रुतिः उपदिशति अत्र ब्रह्मनिष्ठः आचार्यः स्वयं ब्रह्मस्वरूपः अहं ब्रह्मास्मीति अनुभवेन जानाति सः तत्त्वजिज्ञासून् प्रति वदन्नस्ति त्वमपि ब्रह्मैवासि इति अतः अत्र तत्पदार्थे विद्यमानं परोक्षस्वभावं परिहृत्य त्वं शब्देन प्रत्यगात्मत्वं दर्शयति त्वमिति शब्देन विद्यमानं संसारित्वं परिहर्तुं तदेव ब्रह्म इत्युक्त्वा ब्रह्म आत्मनोः जीवात्मपरमात्मनोः अभेदं दर्शयति इदं वाक्यम् अत्र तत्त्वमसीति सद्गुरोः उपदेशः शिष्यस्य उत्तरं किं शिष्योऽपि तत्त्वमसीति न वदेत् शिष्यः श्रुत्वा गुरो मया ज्ञातं किं ज्ञातं तत्त्वमसीति इति न वक्तव्यम् अहं ब्रह्मास्मि इति ज्ञातम् अहं ब्रह्मास्मि इति शिष्यस्य प्रत्युत्तरं तत्त्वमसि इति गुरोः उपदेशः प्रप्रथमे शिष्यः योग्यः सन् विशुद्धान्तःकरणः सन् रागद्वेषादि दोषवर्जितः सत्त्वशुद्धिसम्पन्नः सन् गुरुम् आगत्य नमस्करोति सद्गुरो मह्यं वेदान्तसन्देशम् उपदिश इति पृच्छति तस्य योग्यतां दृष्ट्वा सामर्थ्यं दृष्ट्वा उत्तमाधिकारी इति मत्वा तं प्रति गुरुः वदति तत्त्वमसि इति शिष्यः शृणोति श्रुत्वा मननं करोति संशयः जायते पुनः पृच्छति गुरुः संशयं परिहरति पुनः आगच्छति पुनः शृणोति एवं श्रुत्वा मननं कृत्वा निधिध्यासनं कृत्वा अनन्तरं शिष्यः वदति सद्गुरो भवदनुग्रहेण तत्त्वमसि वाक्यार्थः मया ज्ञातः ब्रूहि किं ज्ञातः भवता अहं ब्रह्मास्मि सत्यं तत्त्वमसि वाक्ये तत्पदेन यत् परं ब्रह्म निर्दिष्टं तदेव ब्रह्म अहमस् ब्रह्मास्मि इत्यत्र ब्रह्मशब्देन सूचितः तथा त्वमिति तत्त्वमसि वाक्ये यः जीवः परामृष्टः स एव जीवः अहं ब्रह्मास्मि इत्यत्र अहं शब्देन निर्दिष्टः अस्ति असि शब्देन त्वं सर्वदा ब्रह्मैवासि न त्वं ब्रह्म भविष्यसि भगवत्पादाः शङ्कराचार्याः वदन्ति नहि तत्त्वमसीत्येतस्य वाक्यस्य अर्थः तत्त्वं मृतो भविष्यसि इति परिणेतुं शक्यते यः भगवत्पादानां हृदये तत्त्वमसि वाक्यं सर्वदा ज्वलति सर्वदा देदीप्यते सर्वदा प्रकाशते शङ्करभगवत्पूज्यपादाचार्याः तत्त्वमसि स्वरूपाः परमपूज्याः मम गुरवः सच्चिदानन्देन्द्र सरस्वती स्वामिनः अहं ब्रह्मास्मि स्वरूपः सर्वदा सर्वत्र अहं ब्रह्मास्मि अपरोक्षानुभवः यथा सर्वेषाम् अज्ञानिनाम् अहं सुब्रायशर्मा अहं गोविन्दराजः अहं कृष्णमूर्तिः अहं नागराजः इति सर्व अपरोक्षानुभवः विद्यते अस्माकं नामरूपात्मकं ज्ञानम् अपरोक्षानुभवः तथैव तेषां सर्वदा अहं ब्रह्मास्मि अहं ब्रह्मास्मि इति विद्यते अहं ब्रह्मास्मि इति न जप्यो मन्त्रः तत्त्वमसि इति च नायं मन्त्रः जप्यः
अनन्तरं शंकर भगवत पूज्य पादाचार्याणां हृदयं नाम ब्रह्मसूत्र भाष्यं। ब्रह्मसूत्र भाष्ये अनेकत्र द्विशताधिक स्थलेषु भगवत्पादैः शंकराचार्यैः तत्त्वमसि वाक्यम् उपदिष्टमस्ति। तथैव वेदान्तेषु सर्वत्र वेदांत भाष्येषु सर्वत्र तत्त्वमसि इति वाक्यार्थः एव विवक्षितः। सर्वेषां वेदान्तानां तात्पर्यं किं? तत्त्वमसि इदानीमेव सर्वकालेषु त्वं ब्रह्म एवासि इत्यर्थः। एकत्र भगवत्पादाः शंकराचार्याः वदन्ति कोऽसौ ब्रह्मविते, ब्रह्मज्ञानी नाम कः? अहं ब्रह्मास्मीति यः स्वानुभवेन निश्चयत्वेन जानाति असावेव ब्रह्मविदः। तस्य ब्रह्मविदः ब्रह्मज्ञानिनः ब्रह्मनिष्ठस्य अनुभवः कीदृशः वर्तते इति पृष्टे भगवान् शङ्करः ब्रह्मसूत्रभाष्ये वदति, पूर्वसिद्ध कर्तृत्व भोक्तृत्व विपरीतम्, अकर्तृ अभोक्तृ स्वरूपम् ब्रह्मैवाहमस्मि सर्वदा, नाहं भूतकाले वा वर्तमानकाले वा भविष्यत्काले वा कर्ता भोक्ता वा आसम् अस्मि भविष्यामि वा इत्यवगच्छति ब्रह्मविद्। सुन्दरं वाक्यं। ब्रह्मज्ञानी मन्यते अहं सर्वदा ब्रह्मैवास्मि, पूर्वं वा अज्ञानदयायां वा इदानीं वा अनन्तरं वा अहं नैव कर्ता भोक्ता वा आसम् अस्मि न भविष्यामि इत्यवगच्छति इति वदन्ति। अतः शङ्करभगवत्पूज्यपादाचार्यः तत्त्वमसि वाक्यार्थं स्वयम् अनुभूय सर्वेषां शिष्याणाम् उपदिष्टवन्तः। तथैव शङ्करभगवत्पूज्यपादाचार्याणां नाम्नि प्रसिद्धम् एकं प्रकरणं विवेकचूडामणिः इति, तत्र सुन्दरतया उपदिश्यते, जन्मवृद्धिपरिणत्यपक्षय व्याधिनाशनविहीनमव्ययं विश्वसृष्ट्यवनघातकारणं ब्रह्मतत्त्वमसि भावयात्मनि। यद्ब्रह्म जन्मवृद्धिपरिणतिम् अपक्षय व्याधिनाशनविहीनं यद्ब्रह्म अव्ययं यद्ब्रह्म जगत्कारणं तदेव ब्रह्मास्मि इति मनसि चिन्तया इति वदन्ति। तथैव स्वरेश्वराचार्याः, ओहो परमाद्भुतं, स्वरेश्वराचार्याः नैष्कर्म्यसिद्धौ तथा तैत्तिरीय बृहदारण्यक वार्तिकयो शतवारं शताधिकवारं तत्त्वमसि वाक्यार्थं स्वीकृत्य विचारं कुर्वन्ति। एकं वदामि, निर्दुःखित्वं त्वमर्थस्य तदर्थेन विशेषणात् प्रत्यक्ता च तदर्थस्य त्वं पदेनास्य सन्निधेः। अत्यन्तं क्लिष्टः श्लोकः, स्वरेश्वराचार्याणां वाक्यानि अत्यन्तक्लिष्टानि विद्यन्ते। ते वदन्ति तत् त्वम् असि त्रीणि पदानि, तत्पदेन यत् परोक्षत्वं दृश्यते तत्परोक्षत्वं परिहर्तुम् असि त्वं शब्देन जीवात्मत्वं सूच्यते। जीवः ब्रह्म इत्युक्ते जीवे विद्यमानं संसारित्वं परिहर्तुं तच्छब्देन तत् इति उच्यते। अतः निर्दुःखं ब्रह्मत्वमसि, असंसारि ब्रह्मत्वमसि, सर्वथा रागद्वेषादिरहितं जन्ममरणादिरहितं निर्विकारं ब्रह्मैव त्वमसि इति उपदिश्यते इति नैषमसिद्धौ वदन्ति। तथा उपदेशसाहस्री इति शङ्करभगवत्पूज्यपादाचार्याणां प्रकरणग्रन्थः। उपदेशसाहस्री इति तत्र एकोनविंशति अध्यायास्सन्ति, नाम एकोनविंशति हत्वम्बत्तु अध्यायास्सन्ति। तत्र अष्टादशे अध्याये तस्य नामधेयमेव तत्त्वमसि प्रकरणमिति। तत्र अनेकान् श्लोकान् उक्तवन्तः भगवत्पादाः शङ्कराचार्याः।
एवं विज्ञात वाच्यार्थे श्रुति लोक प्रसिद्धितः श्रुति ही तत्त्वमसीत्याह श्रोतुर्मोहापनुत्तये श्रोतुः तत्त्वजिज्ञासोः श्रोतुः मुमुक्षोः मोहापनुत्तये दुःख परिहाराय अज्ञान परिहाराय शोक मोह परिहाराय श्रुतिः वदति तत्त्वमसीति तत्त्वमसीति सम्यक् ज्ञाते सति तदा सः कृतकृत्यो भवति इति वदन्ति तथा च नैश्चर्म सिद्धितः एकं वाक्यं स्वीकृत्य वदामि तत्त्वमस्यादि वाक्यानां स्वतः सिद्धार्थबोधनात् अर्थान्तरं न सन्द्रष्टुं शक्यते त्रिदशैरपि तत्त्वमस्य वाक्यस्य सिद्ध अर्थः कः त्वं ब्रह्मासि ब्रह्मैव त्वमसीति जीव ब्रह्मणो ऐक्यमुपदिश्यते निश्चितः अर्थः इमम् अर्थं विहाय अर्थान्तरं कर्तुं त्रिदशैः देवैरपि शक्यते इति वदन्ति सुरेश्वराचार्यः अनन्तरम् एकं वाक्यम् उक्त्वा परिसमापयामि तत्त्वमस्य वाक्यार्थे ज्ञाते सति किं वा प्रयोजनम् यम् ई कृते सति किं वा प्रयोजनम् लेक्चरर् भवति प्रोफेसर् भवति एम् एस् कृतवान् अस्ति ऐ टि बि इ मध्ये एम् एस् कृतवान् अस्ति प्रयोजनं किं प्रतिमासं 5 लक्षरूप्यकाणि सम्पादयति तावदेव खलु वैद्यो भवति एम् बि बि एस् कृत्वा एम् डि कृत्वा एम् एस् कृतवान् अस्ति सः किं प्राप्नोति इत्युक्ते स्वतः नर्सिङ्ग् होम् कृत्वा प्रतिमासम् 1 कोटि रूप्यकाणि सम्पादयति तावदेव तथैव अत्र सद्गुरुम् उपसृत्य तत्त्वजिज्ञासुः एकाग्रतया तत्त्वमस्य वाक्यार्थम् इति जानाति अहं ब्रह्मास्मीति यदा अवगच्छति किं प्रयोजनम् इति पृष्टे अस्मद्गुरुचरणाः सच्चिदानन्देन्द्र सरस्वती स्वामिपादाः एकं मन्त्रं वदन्तः आसन् यस्य तत्त्वजिज्ञासोः अन्तःकरणे मनसि यस्य संन्यासिनः मनसि साधोः यतेः मनसि तत्त्वमसि इति गुरुपदेशं श्रुत्वा अहं ब्रह्मास्मि इति निश्चयज्ञानं भवति तस्य किं प्रयोजनम् भिद्यते हृदयग्रन्थिः छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि तस्मिन् तत्त्वमसि वाक्यार्थे अहं ब्रह्मास्मि इति दृष्टे सति इति वदन्तः आसन् अतः तत्त्वमसि इति उपदेशं वयं सर्वे सम्यक् श्रुत्वा अर्थबोधं कृत्वा निश्चयज्ञानं प्राप्य सर्वे वयम् आनन्दिनः भवाम कर्मातीतः भवाम जीवन्मुक्तः भवाम इति उक्त्वा एतस्य प्रवचनस्य अवकाशं कृतवतां महात्मनां सद्गृहस्थानां तथा सद्गुरुभक्तानां सद्गुरुशङ्कराचार्याणाम् अनुग्रहेण ब्रह्मज्ञानप्राप्तिरस्तु सर्वेषां ज्ञानभक्तिवैराग्यसिद्धिरस्तु सर्वेऽपि भवन्तः तत्त्वमसि वाक्यार्थं सम्यक् श्रुत्वा अर्थज्ञानं प्राप्य सर्वेऽपि भवन्तः ब्रह्मज्ञानिनः भवन्तु सर्वेषां ब्रह्मज्ञानप्राप्तिद्वारा मोक्षप्राप्तिरस्तु इति प्रार्थयित्वा उपन्यासम् इदानीं समाप्तं करोमि ॐ शान्ति शान्ति शान्तिः गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः वन्दे तं सच्चिदानन्दं यतिवर्यं महामतिं वेदवेदान्तसारज्ञं सद्गुरुं प्रणतोऽस्म्यहं श्रीगुरुं प्रणतोऽस्म्यहं सदाहं सम्प्रदायज्ञं संयमीन्द्रं सदाश्रयम् सद्गुरुं सच्चिदानन्दं सदाचारं समाश्रये
ब्रह्मनिष्ठाय विद्महे संयमिन्द्राय धीमहि तन्नः सच्चिदानन्दः प्रचोदयात्। नमो नमः सद्गुरुपादुकाभ्याम्। ಜಯ ಜಯ ಶಂಕರ ಲೋಕಗುರು. ಭಗವತ್ಪಾದ ಶಂಕರರು ಪರಮೇಶ್ವರನ ದಕ್ಷಿಣಾಮೂರ್ತಿ ರೂಪದಲ್ಲಿ ಯಾವ ಈ ಪವಿತ್ರ ಭಾರತದ ಮಣ್ಣಿನಲ್ಲಿ ಅವತರಿಸಿರುವರೋ ಅದೇ ಮಣ್ಣಿನಲ್ಲಿ ನಾವು ಈ ಪವಿತ್ರ ಮಾನವ ಜನ್ಮ ಪಡೆದಿರುವುದು ಹಿಂದೆ ಕೋಟಿ ಕೋಟಿ ಜನ್ಮಗಳಲ್ಲಿ ನಾವು ಮಾಡಿದ ಪುಣ್ಯದ ಫಲವೇ. ಇದು ಸಾಮಾನ್ಯವಲ್ಲ, ಅಮೂಲ್ಯ. ಪರಮಪೂಜ್ಯ ಶ್ರೀ ಶ್ರೀ ಸಚ್ಚಿದಾನಂದೇಂದ್ರ ಸರಸ್ವತಿಯವರಿಗೆ ಶ್ರೀ ಶಂಕರರಲ್ಲಿದ್ದ ಅಪರಿಮಿತ ಭಕ್ತಿ, ಪ್ರೀತಿ, ಶ್ರದ್ಧೆ ಅವರನ್ನು ಶಂಕರರನ್ನಾಗಿಸಿ ಅವರು ಕರ್ನಾಟಕ ಶಂಕರರು ಎಂದಾದರು. ಈ ಕೃತಿಯಲ್ಲಿ ಶ್ರೀ ಶ್ರೀಗಳು ಶಂಕರರ ಜೀವನವನ್ನು, ಶಂಕರರ ಗುರುಭಕ್ತಿಯನ್ನು, ಸಾಧನೆಯನ್ನು, ಕೃತಿಗಳನ್ನು, ಸ್ಪಷ್ಟತೆಯನ್ನು, ವೇದಾಂತಾರ್ಥ ಪ್ರತಿಪಾದನೆಯನ್ನು, ವಸ್ತುತಂತ್ರಜ್ಞಾನ ನಿಷ್ಠೆಯನ್ನು ಸಂಕ್ಷೇಪವಾಗಿ ತಿಳಿಸಿಕೊಟ್ಟಿದ್ದಾರೆ. ಭಗವತ್ಪಾದ ಶಂಕರರ ಹುಟ್ಟಿದ ದಿನವನ್ನು ನಮ್ಮೆಲ್ಲರ ಅಚ್ಚುಮೆಚ್ಚಿನ ಧೀಮಂತ ಸ್ವಚ್ಛ ಪ್ರಧಾನಿ ಶ್ರೀ ನರೇಂದ್ರ ಮೋದಿಯವರು ತತ್ವಜ್ಞಾನಿಗಳ ದಿನ ಎಂದು ಉದ್ಘೋಷಿಸಿರುವುದು ಭಾರತಕ್ಕೆ ಕಿರೀಟವಿಟ್ಟಂತಾಗಿದೆ. ಶಂಕರರ ಜೀವನ ಚರಿತ್ರೆಗಿಂತ ಅವರ ಕೃತಿಗಳಾದ ಭಗವದ್ಗೀತಾ ಭಾಷ್ಯ, ದಶೋಪನಿಷತ್ತುಗಳ ಭಾಷ್ಯ, ಬ್ರಹ್ಮಸೂತ್ರ ಭಾಷ್ಯಗಳು ಪ್ರತಿಯೊಬ್ಬ ಮಾನವನೂ ಓದಿ ಅಭ್ಯಸಿಸಿ ಅನುಭವದಲ್ಲಿ ತಿಳಿದು ಪ್ರಚಾರ ಮಾಡಬೇಕಿದೆ. ಇದರಿಂದಲೇ ಪ್ರಪಂಚದಲ್ಲಿ ನೆಮ್ಮದಿ ಶಾಂತಿ ಸ್ಥಾಪಿಸುವುದು. ಯಾವ ಜಾತಿ, ಮತ ಲಿಂಗ, ದೇಶೀಯತೆಯ ಹಂಗೂ ಇಲ್ಲದೆ ಶುದ್ಧ ಮನಸ್ಸಿನ ಯಾವ ಮಾನವರು ಬೇಕಾದರೂ ಅನುಭವದಲ್ಲಿ ತತ್ವವನ್ನು ಕಾಣಬಹುದು. ಈಗ ಕೇಳೋಣ ಜಯ ಜಯ ಶಂಕರ ಲೋಕಗುರು. ಶಂಕರ ಲೋಕ ಗುರು ಭಯ ಹರ ಶಂಕರ ಭುವನ ಗುರು ಜಯ ಜಯ ಶಂಕರ ಲೋಕ ಗುರು ಭಯ ಹರ ಶಂಕರ ಭುವನ ಗುರು ನಿರ್ಗುಣ ಸುಗುಣಾಕಾರ ಗುರು ನಿರ್ಗತ ನಿಖಿಲಾಕಾರ ಗುರು ಸ್ಥಿತಿ ಸಂಹಾರ ಗುರು ಸರ್ಗಾದಿತ್ರಯ ದೂರ ಗುರು ಸ್ಥಿತಿ ಸಂಹಾರ ಗುರು ಸರ್ಗಾದಿತ್ರಯ ದೂರ ಗುರು ಜಯ ಜಯ ಶಂಕರ ಲೋಕ ಗುರು ಭಯ ಹರ ಶಂಕರ ಭುವನ ಗುರು ಕರುಣಾಮೃತ ಪಾತ್ರ ಗುರು ಗುರು ಗೋವಿಂದ ಛಾತ್ರ ಗುರು ಗುರು ಕರುಣಾಮೃತ ಪಾತ್ರ ಗುರು ಸುರವರ ಪೂಜ್ಯ ಚರಿತ್ರ ಗುರು ಪರಿಚಿತ ಕಾಶಿ ಕ್ಷೇತ್ರ ಗುರು ಸುರವರ ಪೂಜ್ಯ ಚರಿತ್ರ ಗುರು ಪರಿಚಿತ ಕಾಶಿ ಕ್ಷೇತ್ರ ಗುರು ಜಯ ಜಯ ಶಂಕರ ಲೋಕ ಗುರು ಭಯ ಹರ ಶಂಕರ ಭುವನ ಗುರು ಜಯ ಜಯ ಶಂಕರ ಲೋಕ ಗುರು ಭಯ ಹರ ಶಂಕರ ಭುವನ ಗುರು ಪ್ರಸ್ಥಾನ ತ್ರಯ ಭಾಷ್ಯ ಗುರು ಸ್ವಸ್ಥಾನ್ವೇಷ್ವ ವಿಲಾಶ್ಯ ಗುರು ಪ್ರಸ್ಥಾನ ತ್ರಯ ಭಾಷ್ಯ ಗುರು ಸ್ವಸ್ಥಾನ್ವೇಷ್ವ ವಿಲಾಶ್ಯ ಗುರು ವಿಸ್
विस्तृत वेद सुजोष्य गुरु उत्तम शिष्यान्वेष्य गुरु जय शंकर लोक गुरु भय हर शंकर भुवन गुरु जय जय शंकर लोक गुरु भय हर शंकर भुवन गुरु अध्यारोप निरास गुरु विद्या शक्ति विलास गुरु अध्यारोप निरास गुरु विद्या शक्ति विलास गुरु सद्यो मुक्ति निदेश गुरु भेद्यवाद परिहास गुरु जय जय शंकर लोक गुरु भय हर शंकर भुवन गुरु जय जय शंकर लोक गुरु भय हर शंकर भुवन गुरु गुरु पूजित भाष गुरु सुरेश वर्तिक तोष गुरु सुर गुरु पूजित भाष गुरु सुरेश वर्तिक तोष गुरु परिमार्जित गुण दोष गुरु परिपूर्णात्म सुवेश गुरु शंकर लोक गुरु भय हर शंकर भुवन गुरु जय जय शंकर लोक गुरु भय हर शंकर भुवन गुरु स्थापित परमाद्वैत गुरु लोपित निखिल द्वैत गुरु स्थापित परमाद्वैत गुरु लोपित निखिल द्वैत गुरु ख्यापित वेदांतार्थ गुरु प्रापित निज पद सार्थ गुरु जय शंकर लोक गुरु भय हर शंकर भुवन गुरु जय जय शंकर लोक गुरु भय हर शंकर भुवन गुरु विद्यानाश गुरु भक्त वेद्य परमेश गुरु भक्त विद्यानाश गुरु भक्त वेद्य परमेश गुरु भक्त हृद गुहावेश गुरु भक्त हृदय कैलाश गुरु नित्य सच्चिदानंदेन्द्र गुरु नित्य निशोधित बंध गुरु नित्य सच्चिदानंदेन्द्र गुरु नित्य निशोधित बंध गुरु नित्य शुद्ध निष्पंद गुरु नित्य पूज्य गोविंद गुरु जय
जय जय शंकर लोक गुरो भय हर शंकर भुवन गुरो जय जय शंकर लोक गुरो भय हर शंकर भुवन गुरो जय जय शंकर लोक गुरो भय हर शंकर भुवन गुरो जय जय शंकर लोक गुरो भय हर शंकर भुवन गुरो